शिववर्मान् मन्त्रम् तस्मै नमः परमकारणकारणाय दीर्घोद्वलज्वलितपिङ्गललोचनाय नागेन्द्रकरकृदकुण्डलाय पूषणाय परमेन्द्रविष्णुवरतराय नमः शिवाय श्रीमत्प्रसन्नशिपन्नः पूषणाय शैलेन्द्रजावदन सुम्बिधलोचनाय कैलासमन्दिरमहेन्द्रनिहेतनाय लोहत्रयादिहरणाय नमः शिवाय पद्मावदातमणिकुण्डलको वृष्याय प्रचूर प्रचुर सर्चिदाय, पष्माणुशक्तिविहसोत्पलमल्लिकाय नीलाब्जकण्डचत्रुषाय नमः शिवाय लम्बस्त कराल टंस करालविहोटोत्कटभैरवाय कर व्याक्राजिना परदराय मनोहराय त्रैलोक्यनादनमिताय नमः शिवाय दक्षप्रजापतिमहामहनाशनाय सिब्रह्म त्रिभृतानवकातनाय ब्रह्मोर्जितोत्तरकरोटिनिरुक्तनाय योहाय योह हमिताय नमः शिवाय संसारसृष्टिकटनपरिवर्तनाय रक्षासपिशासकनसिद्धिसमाकुलाय चित्रोरक्रहकनेन्द्रनिसेविताय सार्तुलशर्मवासनाय नमः शिवाय तस्माङ्गराहकृदरूपामनोहराय सौम्यवदाधवनमाश्रितमाश्रिदाय मास्रीदा गौरी कडाक्षनयनार्थनिरक्षणाय कोचिरतालतवलाय नमः शिवाय आदित्यसोमवर्णानिलसेविताय यज्ञग्निकृत्रवर्धूमनिघेटनाय रुक्सामवेदमुनिभिः स्तुतिसंयुताय कोपाय कोपनमिताय कोबा नमः शिवाय शिवाष्टहमिदतं पुण्यं यः परेशिवसन्नितो शिवलोहमाप्नोति शिवने सहामोददू.